इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः दिव्यानन्द झाः। प्रथमं मुख्य वार्ताः। गुजरात विधानसभा निर्वाचनस्य द्वितीय चरणाय मतदानानि प्रचाराभियानम् अद्य सम्पन्नतां गमिष्यन्ति। चतुर्दश जनपदानाम् अवशिष्टानां त्रयोनवत्यासनानां कृते मतदानानि सोमवासरे भविष्यन्ति। दिल्ल्यां नगर निगम निर्वाचनार्थं प्रचाराभियानं ह्यः सम्पन्नम्। श्वः प्रातः मतदानानि भविष्यन्ति। राष्ट्रपतिः द्रौपदी मुर्मूः अद्य दिल्ल्याम् अन्ताराष्ट्रिय दिव्याङ्ग दिवस समारोहे दिव्याङ्गजनानां शक्तीकरणाय तत्सम्बद्धेभ्यः जनेभ्यः संघटनेभ्यः राज्येभ्यः जनपदेभ्यश्च वार्षिक राष्ट्रिय पुरस्कारान् प्रदास्यति। केन्द्रीयः रक्षामन्त्री राजनाथ सिंहः उक्तवान् यत् रक्षा वस्तु जलवाहक जलपोताः भारतीय नौसेना तटरक्षक बलानि च दृढीकर्त् महत्वपूर्ण कार्यं कुर्वन्ति। अपि च फीफा विश्व चषक स्पर्धायां स्विट्जरलैण्ड दलं सर्बिया दलं पराजित्य ग वर्गस्य षोडशं चक्रं सम्प्राप्तवत्। अथ वार्ताः विशदीकृत्य। गुजरात विधानसभा निर्वाचनस्य द्वितीय चरणाय प्रचाराभियानं सम्प्रति द्रततरं भवति। द्वितीय चरणस्य मतदानार्थं प्रचाराभियानम् अद्य सम्पन्नं भविष्यति। मतदातृन् आक्रष्ट् सर्वेषां राजनैतिक दलानां नेतारः जनसभाः मार्गीय प्रदर्शनानि च कुर्वन्ति। अध्ना त्रयस्त्रिंशदधिकाष्टशतं प्रत्याशिनः निर्वाचने भागं गृह्णन्ति। प्रधानतया तत्र त्रिकोणीयं द्वन्द्वं वर्तते। अहमदाबाद गांधीनगर सहितानां चतुर्दश जनपदानाम् अवशिष्टानां त्रयोनवत्यासनानां कृते द्वितीय चरणस्य मतदानं सोमवासरे भविष्यति। उत्तरप्रदेशस्य मुख्यमन्त्री योगी आदित्यनाथः, केन्द्रीय मन्त्री स्मृति ईरानी, पुरूषोत्तम रूपाला, भाजपादलस्य अन्ये वरिष्ठ नेतारः च मार्गीय प्रचारं प्रदर्शनं च कुर्वन्ति। अपरतः आपदलीयाः नेतारः, कांग्रेस दलीयाः नेतारः च अद्य मतदातृन् स्वपक्षे कर्तुम् अन्तिम प्रयासं करिष्यन्ति। अपरत्र दिल्ल्यां नगर निगम निर्वाचनार्थं प्रचाराभियानं ह्यः सम्पन्नतां गतम्। प्रचाराभियानस्य अन्तिमे दिवसे भारतीय जनता पार्टीति दलं, आम आदमी पार्टीति दलं, कांग्रेस दलं च समेत्य विभिन्नानां राजनीतिक दलानां नेतृभिः मतदातृन् आक्रष्टुं सर्वात्मना प्रयासाः विहिताः। श्वः प्रातः अष्टवादनात् सार्धपञ्चवादनं यावत् मतदानानि भविष्यन्ति। राष्ट्रपतिः द्रौपदी मुर्मुः अद्य दिल्ल्याम् अन्ताराष्ट्रिय दिव्याङ्ग दिवस समारोहे मुख्यातिथिः भविष्यति। अयं कार्यक्रमः सामाजिक न्यायाधिकारिता मन्त्रालय द्वारा आयोज्यते। राष्ट्रपतिः मुर्मुः दिव्याङ्गजनानां शक्तीकरणाय तत्सम्बद्धेभ्यः जनेभ्यः संघटनेभ्यः राज्येभ्यः जनपदेभ्यः संस्थानेभ्यश्च वार्षिक राष्ट्रिय पुरस्कारान् प्रदास्यति। केन्द्रीय रक्षामन्त्री राजनाथ सिंहः उक्तवान् यत् रक्षा वस्तु वाहक जलपोताः भारतीय नौसेनां तटरक्षक बलानि च दृढीकर्तुं महत्वपूर्णं कार्यं कुर्वन्ति। ह्यः मध्याह्ने मुम्बय्यां रक्षा जलपोत विषये परामर्श समिति कार्यक्रमोपवेशने श्रीसिंहः अवदत् यत् रक्षापोताः यथाकालं वस्तु नयनम् आनयनं च क्षतिं विनैव कुर्वन्ति। रक्षामन्त्रिणा प्रोक्तं यत् भारतीय जलपोतानां कार्यप्रक्रियाम् अवलोक्य अनेके वैदेशिकाः अपि एतेषां प्रशंसां कुर्वन्ति। श्रीमोदिनः आत्मनिर्भर भारतम् इति विचारस्य प्रत्यक्षीकरणे रूपेणैव वर्तते इति रक्षामन्त्रिणा उक्तम्। अन्ते क्रीडावार्तासु, गतरात्रौ फीफा विश्व चषक पादकन्दुक स्पर्धायां स्विट्जरलैण्ड दलं रास अबू अबाड क्रीडांगणे सर्बिया दलं पराजित्य ग वर्गस्य षोडशं चक्रं सम्प्राप्तवत् इति वार्ताः।